ध्येयं सदा परिभवग्नमभीष्टदोहम् तीर्थास्पदं शिवविरञ्चिनुतं शरण्यं भृत्यार्तिहं प्रणतपालभवाब्धिपोतं वन्दे महापुरुषते चरणारविन्दम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। सर्वेभ्यः नमो नमः। विगत दिवसे अस्माकं पार्श्वे एका दुःखदा सूचना सम्प्राप्ता यत् अस्माकं परिचितः तथा च केन्द्रीय संस्कृत विश्वविद्यालयस्य भोपाल परिसरे शोधं कुर्वन् शोधच्छात्रः शिवम तिवारी महोदयः दिवंगतः। तस्य तस्मै श्रद्धाञ्जलिं दातुं ईश्वरः सद्गतिं दद्यात्, अतः इयं सभा आयोजिता। कश्चित् संस्कृतसेवकः यदा अस्माकं परिचितः भवति वा न भवति, किन्तु यथा अस्माकम् अस्ति एव वसुधैव कुटुम्बकम् इति भावना इति धिया यदा कस्यचित् लाभः भवति तदा वयं हर्षम् अनुभवामः, हानिः जायते एवं प्रकारेण किमपि भवति तदा वयम् अपि दुःखम् अनुभवामः। अतः एतत् सर्वं विचिन्त्य उत्तर प्रदेश संस्कृत संस्थानद्वारा इयं शोक सभा श्रद्धाञ्जलिं दातुम् आयोजिता। यथा तत्र अस्ति एव अशोच्यानन्नो शोचस्तं प्रज्ञावादांश्च भाससे, किन्तु तथापि चिन्तिताः तु भवन्ति एव, यतोहि माया तु या महर्षिः नारदः मायायुक्तः अभवत्, तर्हि वयं तु मानवाः, ऋषीणां यः ऋषिः महान् ऋषिः। अतः सर्वप्रथमं अत्र श्रद्धाञ्जलिं दातुम् अहं श्रीमद्भगवद्गीतायाः 2 अध्यायस्य पारायणं कर्तुम् उत्तर प्रदेश संस्कृत संस्थानस्य छात्रा मध्यप्रदेशे निवसति मंदसौर जनपदे गायत्री शांखला महोदय अस्ति। महोदयां निवेदयामि कृपया भवती 2 अध्यायस्य पारायणं करोतु। नमो नमः सर्वेभ्यो। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं श्रीकृष्णं वन्दे जगद्गुरुम्। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ 2. संजय उवाच तन्तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषिदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कूतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन। क्लैब्यम् आत्मगमः पार्थ नैतत्त्वयुपपद्यते। क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। अर्जुन उवाच
कथं भीष्ममहं सङ्ख्येत् द्रोणे च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके हत्वार्थकामास्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्मः कतरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामस्तेव स्थिता प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमान् त्वां प्रपन्नम् न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नवृद्धम् राज्यं सुराणामपि चाधिपत्यम् संजय उवाच एवमुक्त्वा ऋषिकेशं गुणाकेशः परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच ऋषिकेश प्रहसन्निव भारत तेनयोरुभयोर्मध्ये विषिदन्तमिदं वचः श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासु न गतासूंश्च नानुशोचन्ति पण्डिताः न त्वेवाहे जातु नासन् न त्वन्नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारै यौवनै जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुख दुःखदाः आगमापायिनो नित्यास्तां तितिक्षस्व भारत यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्त्वनयोस्तत्त्वदर्शिभिः अविनाशि तु तद्विद्धि येन सर्वमिदं ततम् विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यस्योक्ताः शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत य एनं वेत्ति हन्तारे यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनन्नित्ये य एनमजमव्ययम् कथं स पुरुषः पार्थ कङ्घातयति हन्तिकम्
वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि नैनै छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्थाणुर् अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवे जन्म मृतस्य च तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वदति तथैव चान्यः आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यमवध्योऽयन् देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याद्धियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतम् सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् सम्भावितस्य चाकीर्तिर्मरणादतिरिच्यते भयाद्रणादुपरतं मंस्यन्ते त्वां महारथाः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरन्नु किम् हतो वा प्राप्स्यसि स्वर्गै जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिर् एकेह कुरु नन्दन बहुशाखाह्यनन्ताश्च बुद्धयो व्यवसायिनाम् यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः वेदवादरताः पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपरा
जन्म कर्म फलप्रदां क्रियाविशेष बहुलां भोगैश्वर्य गतिं प्रति भोगैश्वर्य प्रसक्तानां तयापहृत चेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्य विषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेमात्मवान् यावानर्थोदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूर्मा ते सङ्गोऽस्त्वकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्योः समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्ध विनिर्मुक्ता पदं गच्छन्त्यं नामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितधिः किं प्रभाषेत किमासीत व्रजेत किम् श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्रानभिस्नेहस्तत्तत् प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्तासीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषूपजायते सङ्गात् संजायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति
रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति। प्रसादे सर्वदुःखानां हानिरस्योपजायते। प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते। नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिरशान्तस्य कुतः सुखम्। इन्द्रियाणां हि चरताय यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि। तस्माद्यस्य महाबाहु निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। या निशा सर्वभूतानां तस्यै जागर्ति संयमी। तस्यै जागृति भूतानि सा निशा पश्यतो मुनेः। आपूर्यमाण मचल प्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे प्रशान्तिमाप्नोति न कामकामी। विहाय कामान्यः सर्वान् पुमांश्चरति निःस्पृहः। निर्ममो निरहङ्कारः स शान्तिमधिगच्छति। एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति। स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। हरये नमः, हरये नमः, हरये नमः। धन्यवादः महोदय। आत्मतत्व विषय अध्यायस्य श्रीमद्भगवद्गीतायाः सांख्ययोगस्य भवती सोच्चारणं शुद्धं च पारायणं कृतवती। भवत्यै धन्यवादाः। इदानीम् एतदर्थम् इयं संगोष्ठी आयोजिता, इयं सभा आयोजिता, तु तस्मै श्रद्धांजलिं दातुम् आयोजिता। अतः तेषां परिचयं कर्तुं तथा च तस्य कः स्वभावः इत्यादिकं विषये वक्तुम् अहं केन्द्रीयसंस्कृतविश्वविद्यालयस्य भोपालपरिसरस्यैव शिक्षाचार्यस्य छात्रः श्रीमान् पुष्कर तिवारी महोदयः अस्ति। महोदयाय अहं निवेदयामि यत् कृपया वदन्तु। नमो नमः। ओम नमः परमहंसास्वामिचरण कमलचिन्मकरन्दाय भक्तजनमानसनिवासाय श्रीरामचन्द्राय। प्राप्त शिवस्यायुजः श्री शिवम तिवारी महोदयः मूलतः नरसिंहदमो मध्यप्रदेशतः अस्ति। मम अग्रजाः 2014तः केन्द्रीय संस्कृत विश्वविद्यालयस्य भोपाल परिसरस्य प्राक्शास्त्रीतः विद्यावारिधि पर्यन्तम् अध्ययनरताः अस्ति। श्री शिवम तिवारी संस्कृत छात्रेण सह संस्कृत प्रचारकाः, संस्कृत सेवकाः, संस्कृत अध्यापकाः च अस्ति। संस्कृत अभिनय माध्यमेन संस्कृत संभाषणम् अतीव रुचिकरम् अपाठयन् भोपालस्थ विभिन्नेषु क्षेत्रेषु असंस्कृतज्ञानां सामान्यजनानां विश्वविद्यालय छात्राणां शिक्षकाणां च कृते संस्कृत संभाषणम् अपाठयन्। न केवलं भोपाले अपितु भोपालस्थ समीपे ये जनपदेष्वपि संस्कृतं प्रचारं च कृतवन्तः।
संस्कृतग्रामः चिरिग्रामः मध्यप्रदेशे अस्ति। तत्रापि महोदयाः संस्कृत अध्यापनं प्रचारं प्रसारं तत्र कृतवन्तः। संस्कृत भारतौ असर्वकारीयसङ्घटनमस्ति, सर्वेभ्यः वयं जानीमः। तत्र ये अभारते कार्यक्रमाः विद्यते तत्रापि शिवं महोदयाः श्रीशिवं महोदयाः भागं गृहीतवन्तः, संस्कृतस्य प्रचारं प्रसारं कृतवन्तः। आमुखपटलेषु अपि विभिन्नेषु आमुखपटलेषु अपि संस्कृतस्य प्रचारं प्रसारं कृतवन्तः। यूट्यूब् मध्ये अपि विभिन्नानि चलच्चित्राणि तत्र सन्ति। ते सामान्यजनाः ते तत्र गत्वापि द्रष्टुं शक्यते। शिक्षाविषयेपि पारङ्गताः अस्ति। मूलस्वभावः तु बहु सरला अस्ति, यथा सर्वे जानन्ति एव। बहु सरलाः प्रचारकाः विभिन्नेषु क्षेत्रेषु कार्यं कृतवन्तः। अत्र शिक्षा विद्याभारती कार्यं प्रचलति एव। तेषां संगोष्ठी मध्ये तत्र एतादृशी घटना अभवत् इति अहम् अत्रैव ब्रवामि। ओम शान्ति। ओम। महद्दुःखस्य विषयः, किन्तु यथा अस्माकं शास्त्रे उक्तमस्ति, यः अत्र आगच्छति गच्छति एव। किं कुर्मः? भगवतः यद् विधानम् अस्ति ततः वयं पारं कर्तुं न शक्नुमः। इदानीं महोदयः यथा उक्तवान् यत् महोदय यूट्यूब् मध्ये अपि आसीत्, शिक्षयन् आसीत्, अतः किञ्चित् अस्ति तस्य विषये अहम् अत्र दर्शयामि भवद्भ्यः। नमः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे तत्र नाम आसीत् नागपुरे अखिलभारतीययोगसम्मेलनं। तत्रापि मन्ये महोदयः गतवान् आसीत्। एतत् चित्रं दृष्ट्वा अहम् अनुस्मरामि। महोदयस्य किञ्चित् अहं शिवमानसपूजामिति दर्शयामि। रत्नैकल्पितमासनं हिमजलैः स्नानं च देव्याम्बरं नानारत्नविभूषितं मृगमदा मोदाङ्कितं चन्दनं जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते हृत्कल्पितं गृह्यताम्। ॐ नमः शम्भवाय, ॐ नमः शिवाय। समयः न्यूनः, अतः अधिकं न अहं दर्शयामि। इतोपि तत्र कल्पितमासनं हिमजल अग्रे अहं केन्द्रीयसंस्कृतविश्वविद्यालयस्य भोपालपरिसरस्यैव श्रीमान् रामायणमिश्रमहोदयः अस्ति, यः शोधच्छात्रः अस्ति। तु महोदयान् निवेदयामि, कृपया तस्य विषये कृपया अस्मान् बोधयन्तु, वदन्तु। नमो नमः। नमः संस्कृताय। यदा शिवं महोदयाय अहं वदामि, शिवं महोदयः न केवलं मम मित्रम् आसीत्, अपि तु मम गुरुभ्राता अपि आसीत्। सः सदैव जिज्ञासु अध्यवसायी च आसीत्।
यदा अध्ययनकाले सः मम न केवलं मित्रम् अपि तु प्रेरणास्रोतः अपि आसीत्। स्मरामि तस्य विचाराः सदैव गम्भीराः तथा तस्य स्वभावः मधुरः आसीत्। संस्कृतस्य प्रति तस्य प्रेमं निष्ठा च अतुलनीयः वर्तते। यथा सः संस्कृतभाषायाः अपि प्रगाढं प्रेमम् आचरति स्म। तस्य जीवनं संस्कृतस्य प्रसाराय समर्पितम् आसीत्। यदा महोदयः यदा दृश्यते सः केवलं संस्कृतं न पठति स्म अपि तु अन्यान् अपि इदं कथं पठितुं शक्यते तस्मान् बोधितवन्तः महोदयः। यः संस्कृतभारत्याः अनन्तरम् अन्येऽपि संस्थासु संयोजनं कृत्वा संस्कृतभाषायाः प्रचारः प्रसारः संवर्धनं च अकरोत्। यथा तेन स्वस्य जीवनं संस्कृतभाषायाः पुनरुत्थानाय तत्सम्बन्धाय च समर्पितम्। संस्कृतस्य व्यवहाररूपेण कथं तस्य प्रतिष्ठा भवेत् तेषां कृते अपि बहूनि प्रयासानि महोदयैः कृतानि। संस्कृतभारत्याः माध्यमेन च सः बहुषु शिबिरेषु व्याख्यानेषु प्रक्रियासु च सहभागी अभवत्। तस्य उद्देश्यम् आसीत् यत् संस्कृतभाषायाः माध्यमेन भारतस्य संस्कृत ऐकैक्यं समृद्धिं च प्रोत्साहितं भवेत्। तेषां यूट्यूब् मध्ये अपि संस्कृतं शिक्षितुं बहवः चित्रपटाः उपस्थिताः सन्ति। तथा च संस्कृतस्य शब्दानाम् उपयोगं कथं क्रियते इति विषये तेन चित्रपट निर्मीय यूट्यूब् मध्ये स्थापिताः। तस्य योगदानम् अस्मान् शिक्षयति यत् एकः पुरुषः दृढसङ्कल्पेन समर्पणेन यत् च कियत् अधिकं कर्तुं शक्नोति तस्य स्मृतिः कार्यं च सर्वदा अस्मान् प्रेरयति। अद्य महोदयः अस्माकं मध्ये नास्ति तदा मम हृदयं शून्यम् अनुभवति। शिवं महोदयः मित्राणां प्रति सहायकारी अपि आसीत् तथा परोपकारी तत्परः च आसीत्। तस्य व्यक्तित्वे यदा अहं पश्यामि नम्रता करुणा च प्रतिफलिते। सः सर्वेषां प्रियः आसीत् तथा अन्येषां दुःखेषु संवेदनशीलः च अपि आसीत्। शिवं महोदयः संस्कृत नाटके अपि बहु उत्तमः आसीत्। सदैव उत्साहेन कृत्यम् आचरन्ति स्म। तस्य आकस्मिक निधनं यदा दृश्यते हृदयविदारकम् अस्ति, किन्तु मम स्मृतिषु सर्वेषु स्मृतिषु सः सदा जीवति। तस्य मृत्यत्वं मम जीवनस्य अमूल्यम् अंशम् अस्ति। तस्य निधनं न केवलं मम दुःखाय अपि तु संस्कृत परिवारस्य महद्हानिः, किन्तु तस्य योगदानं चिरकालं स्मृतिपथम् आलोकयिष्यति। शिवमः स्मृत्याम् आगच्छति तदा मनसि गर्वः एव उत्पद्यते। शिवं महोदयस्य जीवनं लघु आसीत् तथापि तस्य कृत्यैः सः अमरः अभवत्। तस्य स्मृतिः सर्वदा प्रेरणामयं भविष्यति। अहं प्रार्थये यदा भगवान् तस्मै शान्तिं प्रदानं कुर्यात् तथा तस्य आत्मा दिव्यलोकं प्राप्नुयात्। यदा कथ्यते अपि न हि स्मृतिर्यस्य विलोपमेत स जीवति नाम स्मृतोऽपि लोक। तस्मै दिव्यात्मनै नमः। विनम्र श्रद्धांजलि। नमो नमः। धन्यवादः। धन्यवादः रामायण मिश्र महोदयः। भवन्तः शिवं तिवारी महोदयस्य विषये उक्तवन्तः। कठोपनिषदि एकः श्लोकः अस्ति, हन्ता चेन्हन्यते हन्तुं हतश्चेन्मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते इति विचिन्त्य तथा च संस्कृतसेवां कुर्वन् आसीत्। अतः सश्रद्धया अहं चिन्तयामि भगवतः चरणेषु तस्य स्थानं स्यात्। इदानीम् अहम् अस्माकं समन्वयगणेषु समुपस्थिताः सन्ति
दिव्यरञ्जन श्रीमन्तः दिव्यरञ्जन महोदयान् निवेदयामि यत् कृपया तस्मै महोदयाय श्रद्धाञ्जलि दातुं कृपया स्ववचोभिः आत्मानम् उपकुर्वन्तु। श्रीमन्तः दिव्यरञ्जन महोदयाः। तो यतः समीहसे तथो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः। ओम शांति शांति शांति। अत्र महदयं दुःखस्य विषयः अस्माकं भ्रातृषु संस्कृतमातुः एकः पुत्रः सम्प्रति अस्मन्मध्ये नास्ति इत्युक्ते तस्य शरीरस्य परिभाषा, तस्य कार्याणि तत्सदैव अस्माकं मध्ये आसन् सन्ति अथ च स्थास्यन्ति अपि। सर्वादौ पवित्रात्मने अहं सद्गति शान्ते च ईश्वरस्य चरणेषु प्रार्थनां विनिवेदयामि। संचरति गच्छति इति संसारः। प्रतिदिनं संचरणं चलति, चलनं चलति, आगच्छति गच्छति, जायते पुनः समाप्तिर्भवति। एताः प्रक्रियाः यत्र जायन्ते यत्र भवन्ति तन्नाम संसारः इति। यस्य जन्म भवत् तस्य मृत्युः अपि सन्ति। यथा वयं समेपि गीतायां पठामः, वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णा न्यन्यानि संयाति नवानि देहि। यथा मनुष्यः इहलोके स्ववस्त्राणि परिवर्तयति, स्वशरीरस्य कृते वस्त्राणि परिवर्तयति, तथैव आत्मापि वस्त्ररूपेण शरीरं परिवर्तयति। वस्तुतः मृत्युसंज्ञा यत्र वयं दद्मः मृत्युः स नास्ति। मृत्युः कः? यदा वयं समेपि जीवन्तोऽपि आत्मानं न जानीमः स एव मृत्युः। परम् अस्माकं भ्राता स्वकर्तव्यं जानाति स्म, स्वकर्तव्यानुगुणं स्वकार्याणि अपि करोति स्म। तथैव महदावश्यकं यदा भवन्तः वयं समेपि अत्र जीवामः तत्र अस्माकं कार्याणि तादृशानि भवेयुः यानि कार्याणि जनाः सर्वदा स्मरेयुः, प्रेरणास्रोतांश्च भवेयुः। उक्तं च धनानि भूमौ पशवश्च गोष्ठे नारी गृहद्वारी सखा श्मशाने देहश्चितायां परलोकमार्गे धर्मानुवो गच्छति जीव एकः। अर्थात यदा मृत्युः भवति, जीवः गच्छति, तदानीं किं भवति? धनानि भूमौ, अस्माकं धनानि सन्ति, तानि भूमौ एव तिष्ठन्ति, वयं नीत्वा जीवः न गच्छति। तथैव पशवश्च गोष्ठे, ये पशवः सन्ति गोष्ठेषु एव तिष्ठन्ति, ते जीवेन सार्धं न गच्छन्ति। नारी गृहद्वारी, अस्माकं या भार्या भवति, अर्धांगिनी भवति, सा केवलं
गृहस्य द्वारं यावत् गच्छति। सखा श्मशाने ये अस्माकं मित्राणि भवन्ति श्मशानपर्यन्तं गच्छन्ति। अस्माकं शरीरं यं प्रति सर्वदा अस्माकं लोभः भवति, तस्य देहः शरीरः चितायाम् एव भस्मीभूतः भवति। परलोकमार्गे जीवेन सह यदा गच्छति, कः गच्छति? केवलं धर्मानुगो गच्छति जीवः। धर्म एव जीवेन सह गच्छति। धर्म कः? भवन्तः समेऽपि विज्ञाः धर्मस्य लक्षणानि जानन्ति। प्रतीक्षमा दमोस्तेयं शौचमिन्द्रियनिग्रहः धीर्विद्या सत्यमक्रोधो दशकं धर्मलक्षणम्। तो अस्माकं समेषामपि कर्तव्यम् एतत् ध्येयम्। अस्माभिः सर्वैरपि सर्वदा धर्मः आचरणीयः। धर्मः कथं भविष्यति? अस्माकं कर्मणा। कर्माणि कुर्मश्चेत् धर्माचरणं तदेव। स्वकर्तव्यपालनं कुर्मश्चेत् धर्माचरणं तदेव। यथा अस्माकं भ्राता कर्तव्यनिष्ठया तत्र कर्तव्यपालनं कृतवान्। अस्माकं कृते प्रेरणास्रोतः एव सदैव सः अस्माकं मनस्सु भास्यति। पुनरेकवारं तस्मै अहं श्रद्धाञ्जलिं समर्पयम्। ईश्वरस्य चरणेषु प्रार्थयम्। स्वां गिरां विरमामि। ओम शांति। धन्यवादः महोदयाय। अधुना वयं शिवं तिवारी महोदयाय श्रद्धाञ्जलिम् अर्पयितुं दातुम् अर्धनिमेषं यावत् शान्तं भवामः। अनन्तरं शान्तिमन्त्रेण अस्याः सभायाः समापनं भविष्यति। ओम। ओम अस्तु। धन्यवादः। भवन्तः सर्वेपि संस्कृतसेवकस्य कृते श्रद्धाञ्जलिं दातुम् अत्र समुपस्थिताः। अतः अहं सर्वेभ्यः अपि धन्यवादं ज्ञापयामि। अधुना शान्तिमन्त्रम् उक्त्वा विरमामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सुशान्तिर्भवतु, सर्वाष्टशान्तिर्भवतु। नमो नमः। नमो नमः। तर्हि अत्र महोदयस्य अनुमतिं स्वीकृत्य वयं समापयामः।